इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायम् ईश्वरस्य महात्मनः तदा प्रभृति चैवायम् ईश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः तदा प्रभृति चैवायम् ईश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्रापतेन तण्डीकृतोऽभवत् यतस्तण्डिः पुरा प्रापतेन तण्डीकृतोऽभवत् यतस्तण्डिः पुरा प्रापतेन तण्डीकृतोऽभवत् ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्रापतेन तण्डीकृतोऽभवत् स्वर्गाच्चैवात्र भूर्लोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं स्वर्गाच्चैवात्र भूर्लोकं दण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं निगदिष्ये महाबाहो स्तवनामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्मपराणामपि यत्परम् स्वर्गाच्चैवात्र भूर्लोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् निगदिष्ये महाबाहो स्तवनाम् उत्तमं स्तवम् ब्रह्मणाम् अपि यद्ब्रह्म पराणामपि यत्परम् निगदिष्ये महाबाहो स्तवनामुत्तमं
उत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्मपराणामपि यत्परम् तेजसाम् अपि यत्तेजस् तपसामपि यत् तपः तेजसामपि यत् तेजस् तपसामपि यत् तपः तेजसामपि यत् तेजस् तपसामपि यत् तपः शान्तानाम् अपि यः शान्तो शान्तानाम् अपि यः शान्तो द्युतीनामपि या द्युतिः द्युतीनामपि या द्युतिः तेजसामपि यत् तेजस् तपसाम् अपि यत् तपः शान्तानाम् अपि यः शान्तो द्युतीनामपि या द्युतिः दान्तानाम् अपि यो दान्तो धीमताम् अपि या च धीः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानाम् अपि यो देवानामपि यो देव ऋषीणामपि यस्त्वृषिः ऋषीणामपि यस्त्वृषिः ऋषीणामपि यस्त्वृषिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देवानामपि यो देव ऋषीणामपि यस्त्वृषिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देव ऋषीणामपि यस्त्वृषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभवतामपि रुद्राणामपि यो रुद्रः प्रभवतामपि दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देव ऋषीणामपि यस्त्वृषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणम् योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभवतामपि
योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः सर्वभूतात्मभूतस्य हरस्यामित तेजसः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामान् अवाप्स्यसि यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामान् अवाप्स्यसि सर्वान् कामानवाप्स्यसि अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि वासुदेव उवाच ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिर्नाम सङ्ग्रहमादितः उपमन्युरुवाच ब्रह्म प्रोक्तैर्षि प्रोक्तैर्वेद वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभं श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्तं सनातनम्
वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवन् देवं भक्तस्त्वं परमेश्वरम् तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनम् न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते कस्तस्य शक्नुयाद्वक्तुं गुणान् कार्त्स्न्येन माधव किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादात् तस्य धीमतः अप्राप्य तु ततो नुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातस्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योनेर्महात्मनः नाम्नां किञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना दशनामसहस्राणि यान्याः प्रपितामहः तानि निर्मथ्य मनसा दध्नो घृतमिवोद्धृतम् गिरेः सारं यथा हेमपुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तथैतत्सारमुद्धृतम् सर्वपापापहमिदं चतुर्वेदसमन्वितम् प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्दधानास्तिकाय च नाश्रद्दधानरूपाय नास्तिका याजितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरम् स कृष्णनरकं याति सह पूर्वैः सहात्मजैः इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम् यं ज्ञात्वा अन्तकालेऽपि गच्छेत परमां गतिम् पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्राप तेन तण्डीकृतोऽभवत् स्वर्गाच्चैवात्र भूर्लोकं तण्डिनाह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्मपराणामपि यत्परम् तेजसामपि यत्तेजस्तपसामपि यत्तपः शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः
दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देवर्षीणामपि यस्त्वृषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु यच्छ्रुत्वा मनुजौ व्याघ्र सर्वान् कामानवाप्स्यसि। ॐ